प्रिय भक्तों, अगर आपको किसी से डर लगता है, अगर आपके जीवन में या आसपास पड़ोस में बुरे लोग रहते हैं, कोई व्यक्ति आपको यदि परेशान करता है, आपके परिवार के साथ किसी ने बुरा किया हो या करना चाहता है, या फिर कोई आपका शत्रु है, तो आप बहुत ही सही जगह पर आए हैं भक्तों, क्योंकि आज के बाद इन सभी शत्रुओं का सदा के लिए अंत हो जाएगा। बुरी नज़र का भी सदा सदा के लिए अंत हो जाएगा भक्तों। अगर आपको यह वीडियो दिखे तो समझ लेना कि आपका बुरा समय अब समाप्त होने वाला है। स्वयं माता बगलामुखी आपको अपनी दिव्य कृपा प्रदान करना चाहती है। नमस्कार भक्तों, आप लोग कैसे हो? प्रभु की कृपा से आप सुखी होंगे, स्वस्थ होंगे। आप सभी को हमारे निश्चल भक्ति खोज चैनल पर हार्दिक स्वागत है। आज हम आपको भगवती पीताम्बरी माँ बगलामुखी का एक ऐसा घातक एवं चमत्कारी मंत्र सुनाने वाले हैं जो केवल और केवल शत्रु का दमन करने और उसका संपूर्ण विनाश करने के लिए ही निर्मित किया गया था। सभी शत्रुनाशक मंत्रों में यह मंत्र अत्यंत ही विनाशकारी है, जिसका केवल 1 से 8 बार जाप करने मात्र से आपको कुछ ही घंटों में इसका असर दिखना चालू हो जाएगा। स्वयं माँ बगलामुखी आपके सभी शत्रुओं को काल के दर्शन करा देगी। इस शत्रुनाशक मंत्र के बारे में बहुत ही कम लोग जानते हैं भक्तों, इसलिए सनातन प्राचीन ग्रंथों में इस मंत्र को महाघातक एवं सर्वशक्तिशाली मंत्रों की श्रेणी में रखा गया है। जो भी साधक किसी द्वंद्व से पहले यदि इस मंत्र का 1 से 8 बार जाप करता है या श्रद्धा और विश्वास के साथ सुन भी लेता है तो उसकी विजय निश्चित है। आपके परिवार में आज के बाद सुख शांति सदैव बनी रहेगी। साथ ही जीवन के सभी संकट बाधा हमेशा हमेशा के लिए दूर हो जाएंगे। यह मंत्र इतना ज़्यादा प्रभावशाली है कि एक बार जागृत होने पर आपके सभी शत्रुओं का संपूर्ण विध्वंस करेगा। परंतु यह सब तभी संभव होगा जब आप इस सिद्ध मंत्र का 1 से 8 बार जाप करके इसे जागृत करेंगे। मंत्र इतना अधिक घातक है कि एक बार भी यदि जिस किसी भी शत्रु का नाम लेकर छोड़ देंगे तो उसका अंत करके ही उसकी ऊर्जा शांत होगी। इस बात का विशेष ध्यान रखें। शत्रु किसी भी प्रकार से इस प्राचीन अमोघ मंत्र के प्रभाव से बच नहीं सकता। किसी भी प्रकार का प्रयास क्यों न कर ले, कोई लाभ नहीं होगा, कोई नहीं बचा सकता। लाखों करोड़ों वर्षों पहले कुछ महान ऋषि मुनियों ने इस मंत्र को स्वयं माँ बगलामुखी की दिव्य ऊर्जा से निर्मित किया था, इसलिए यह मंत्र कभी विफल नहीं होता। इस मंत्र की उत्पत्ति केवल और केवल शत्रुओं को, बुरे लोगों को क्षति पहुंचाने, क्षत विक्षत करने और उनका समूल नाश करने के लिए बनाया गया था। धर्म ग्रंथों शास्त्रों में इस मंत्र का प्रयोग वर्जित किया गया था। केवल बहुत अधिक विशेष प्रयोजन पड़ने पर ही इसके प्रयोग करने का विधान है। अगर आप किसी भी कारण से इस मंत्र का 1 से 8 बार जाप नहीं कर पा रहे हैं तो इसके लिए बहुत ही सरल उपाय है कि केवल आपको इस मंत्र को प्रतिदिन अपने मोबाइल फ़ोन में चलाकर छोड़ देना है। परंतु ध्यान रहे कि इस विधि को गुप्त रूप से करना है। ऐसा करने से भी आपको वही फल प्राप्त होगा जो मंत्र को जाप करने से मिलता है। बस कुछ ही दिनों में आपके आस पड़ोस में जितने भी बुरे लोग हैं, शत्रु हैं, उन सब का खात्मा हो जाएगा। ध्यान रहे, मंत्र चलते समय बीच में रुकने न पाए, कोई बाधा अवरोध न आए, अन्यथा मंत्र की दिव्य ऊर्जा शक्ति काम करना बंद कर देगी। यह मंत्र एक बार जागृत होने के बाद इसे विफल करना असंभव है। यह अपना कार्य संपन्न करके ही शांत होगा। इसलिए मंत्र को बहुत सोच समझ कर ही प्रयोग करें। इसका किसी पर गलत उपयोग न करें। भक्तों, आपकी सुविधा के लिए हम मंत्र पढ़ कर दे रहे हैं। कृपया श्रद्धा और विश्वास के साथ मंत्र श्रवण करें। तो चलिए भक्तों, इस महाघातक मंत्र का पाठ आरंभ करते हैं। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ओम बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ओम ह्लीं बगलामुखी देव्यै ह्लीं ओम नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ ह्लीं बगलामुखी देव्यै ह्लीं ॐ नमः। ॐ बगलामुखी देव्यै ह्लीं ह्रीं क्लीं शत्रुनाशं कुरु।